श्रीगणेशाय नमः। अथ श्री शिवगौरी स्तोत्र। श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छितां तरुणारुणारुणतनुं त्रिलोचनां ललितां भजे ललितचन्द्रचूलिकां ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणाद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनी सौन्दर्यस्य महीं नवाब्दवयसा गौरीं कुलालापिनीं माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनीं बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् अरुणाभ परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूर्णाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुसकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीं उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तं इन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवम् अवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुम् चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं समुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्।
श्री शिवगौरी दिव्यार्पणमस्तु। श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणाद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनी सौन्दर्यस्य महीं नवाब्दवयसा गौरीं कुलालापिनी माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनी बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोऽव्यात् अरुणाभ परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूर्णाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुसकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तं इन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवम् अवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्री शिवगौरी दिव्यार्पणमस्तु।
श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणाद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनी सौन्दर्यस्य महीं नवाब्दवयसा गौरीं कुलालापिनी माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनी बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णम् सौन्दर्यराशिवपुषं दशवर्षदेश्यम् वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् अरुणाभ परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूर्णाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुसकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तं इन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवम् अवधूतं दिगम्बरम् भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुम् चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणम् ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्री शिवगौरी दिव्यार्पणमस्तु।
श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणाद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनी सौन्दर्यस्य महीं नवाब्दवयसा गौरीं कुलालापिनी माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनी बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् अरुणाभ परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूर्णाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुसकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपा सहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तं इन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवम् अवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्री शिवगौरी दिव्यार्पणमस्तु।
श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणाद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनी सौन्दर्यस्य महीं नवाब्दवयसा गौरीं कुलालापिनी माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनी बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णम् सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोऽव्यात् अरुणाभ परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूर्णाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुसकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तम् इन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवम् अवधूतं दिगम्बरम् भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुम् चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्री शिवगौरी दिव्यार्पणमस्तु।
श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणाद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनी सौन्दर्यस्य महीं नवाब्दवयसा गौरीं कुलालापिनी माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनी बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् अरुणाभ परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूर्णाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुसकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तं इन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवम् अवधूतं दिगम्बरम् भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुम् चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणम् ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्री शिवगौरी दिव्यार्पणमस्तु।
श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणाद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनी सौन्दर्यस्य महीं नवाब्दवयसा गौरीं कुलालापिनी माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनी बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् अरुणाभ परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूर्णाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुसकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तं इन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवम् अवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुम् चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्री शिवगौरी दिव्यार्पणमस्तु।
श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणाद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनी सौन्दर्यस्य महीं नवाब्दवयसा गौरीं कुलालापिनी माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनी बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णम् सौन्दर्यराशिवपुषं दशवर्षदेश्यम् वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् अरुणाभ परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूर्णाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुसकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तम् इन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवम् अवधूतं दिगम्बरम् भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुम् चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणम् ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्री शिवगौरी दिव्यार्पणमस्तु।
श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणाद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनी सौन्दर्यस्य महीं नवाब्दवयसा गौरीं कुलालापिनी माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनी बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् अरुणाभ परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूर्णाम् अन्नप्रदाननिरतां स्तनभारनम्राम् नृत्यन्तमिन्दुसकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तं इन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवम् अवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्री शिवगौरी दिव्यार्पणमस्तु।
श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणाद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनी सौन्दर्यस्य महीं नवाब्दवयसा गौरीं कुलालापिनी माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनी बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षकोऽव्यात् अरुणाभ परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूर्णाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुसकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादम् समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तं इन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवम् अवधूतं दिगम्बरं भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुं चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्वसाक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्री शिवगौरी दिव्यार्पणमस्तु।
श्रीनिपाशपुष्पसरपुण्ड्रचापकैः करपङ्कजैः कलितभक्तवाञ्छिताम् तरुणारुणारुणतनुं त्रिलोचनाम् ललितां भजे ललितचन्द्रचूलिकाम् ललिता विभूषितनिजाङ्गमूर्तये ललितेषु चापश्रेणिपाशपाणये उदयारुणाद्युतिमुषे दयाजुषे मदनेश्वराय महते नमो नमः। पञ्चशिखोच्चमञ्चनिकटे चक्रासनाध्यासिनी सौन्दर्यस्य महीं नवाब्दवयसा गौरीं कुलालापिनी माला पुष्पश्रेणीगुणाञ्चितकरां पूगप्रमाणस्तनी बालां श्रीललिताम्बिका दुहितरं लीलासमुद्रां भजे चिन्तामणिग्रहवराञ्चितशक्तिचक्र रक्षाकरं कलितकुङ्कुमरक्तवर्णं सौन्दर्यराशिवपुषं दशवर्षदेश्यं वन्दे कुमारमदनेश्वरमिन्दुमौलिम् अपराजितनामधेयमश्वं सुखमारूढवती सुवर्णवर्णा विलसन्मणिवेत्रपाशहस्ता परिभूयात् परमेश्वरी सपत्नान् अधिरुह्य जपारुणं तुरङ्गं करपद्माञ्चितवेत्रपाशशक्तिः परिभूतविपक्षपक्षको व्यात् अरुणाभ परमेश्वरी सहायः रक्तां विचित्रवसनां नवचन्द्रचूर्णाम् अन्नप्रदाननिरतां स्तनभारनम्रां नृत्यन्तमिन्दुसकलाभरणं विलोक्य हृष्टां भजे भगवतीं भवदुःखहन्त्रीम् उदञ्चिता कुञ्चितवामपादं समञ्चिता हिन्दुकृशानुहस्तम् अन्नप्रदां वीक्ष्य मुदा महेशीं नटन्तमाद्यं नटमाश्रयामः अरुणारुणकोटितुल्यकान्तिं श्रीनिपाशाभयवाञ्छितप्रदानैः अनुरक्तकरां नवेन्दुचूडाम् अखिलेशीं भुवनेश्वरीं भजामः बालेन्दुकलितोत्तंसं बालारुणसमद्युतिं पाशाङ्कुशवराभीति करं शम्भुं समाश्रये कुलाचलकुतूहलं कुसुमचापसञ्जीवनं कुचे कलितवल्कलं गुरुकृपारसं लोचने जपासहृदयं रुचौ जपवटाभिरामं करे जटानिबिडितं कचे जयति जीवितं शाम्भवम् दत्तात्रेयं शिवं शान्तं इन्द्रनीलनिभं प्रभुम् आत्ममायारतं देवम् अवधूतं दिगम्बरम् भस्मोद्धूलितसर्वाङ्गं जटाजूटधरं विभुम् चतुर्बाहुमुदाराङ्गं प्रफुल्लकमलेक्षणं ज्ञानयोगनिधिं विश्वगुरुं योगिजनप्रियं भक्तानुकम्पिनं सर्व साक्षिणं सिद्धसेवितम् एवं यः सततं ध्यायेत् देवदेवं सनातनं स मुक्तः सर्वपापेभ्यो निःश्रेयसमवाप्नुयात्। श्री शिवगौरी दिव्यार्पणमस्तु।